नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य श्रीदेवी दुर्गायाः इत्युक्ते वासंतिक चैत्र दुर्गायाः दशमी अस्ति। एतस्यां वासंतिक चैत्र दुर्गा दशम्यां वयं देवी भागवतोपपुराणम् अद्य आलोचनां करिष्यामः। सर्वे भवन्तः जानन्ति यत् देवी भागवतोपपुराणं भगवान् व्यासदेवः एव रचयामास। देवी भागवतोपपुराणे 12 स्कन्धाः सन्ति। यथा श्रीमद्भागवत महापुराणे 12 स्कन्धाः सन्ति, तथैव एतस्मिन् देवी भागवतोपपुराणे अपि 12 स्कन्धाः भवन्ति। यथा श्रीमद्भागवत महापुराणे 18,000 श्लोकाः इत्युक्ते 18,000 श्लोकाः भवन्ति। तथैव एतस्मिन् देवी भागवतोपपुराणे अपि 18,000 श्लोकाः भवन्ति। देवी भागवतोपपुराणस्य वक्ता श्रोतारो वेदव्यास जनमेजयो भवतः। देवी भागवतोपपुराणस्य मुख्य विषयः देवी तत्त्वं भवति। देव्याः विविधेषु रूपेषु पंच प्रकृति निरूपणं मुख्यं भवति। देव्याः पंच प्रकृतयः इत्थं भवन्ति। यथा दुर्गा प्रकृतिः, राधा प्रकृतिः, लक्ष्मी प्रकृतिः, सरस्वती प्रकृतिः, सावित्री प्रकृतिः इति पंच प्रकृतीनां मुख्यत्वं देवी भागवतोपपुराणे 9 स्कन्धे आलोचितं वर्तते। देवी भागवत उपपुराण दृष्ट्या दुर्गा गणेशस्य जननी भवति। अतः उच्यते गणेश जननी दुर्गा। देवी भागवतोपपुराणे पंच प्रकृतयः कथिताः सन्ति। देवी भागवतोपपुराणे याः पंच प्रकृतयः उक्ताः सन्ति तासु सर्वशक्ति स्वरूपा दुर्गा प्रकृतिः भवति। देवी भागवतोपपुराण दृष्ट्या सर्वसंपत् स्वरूपा लक्ष्मीः भवति। इत्युक्ते लक्ष्मी प्रकृतिः भवति। देवी भागवतोपपुराण दृष्ट्या शुद्ध सत्व स्वरूपा सरस्वती प्रकृतिः भवति। देवी भागवतोपपुराण दृष्ट्या परमानंद स्वरूपा राधा इत्युक्ते राधा प्रकृतिः अस्ति। देवी भागवतोपपुराण दृष्ट्या पंच प्रकृतिषु मूलस्थानीया प्रकृति
प्रकृतिः राधा प्रकृति भवति। मधुकैटभवध देवी भागवतोपपुराणे प्रथमस्कन्धे आलोचिताः अस्ति। देवी भागवतोपपुराणे मधुकैटभौ मृथाहार विहारयोः प्रतीकौ भवतः। देवी भागवतोपपुराण दृष्ट्या महिषासुराः मोहस्य प्रतीकाः भवति। यादृशं महिषासुरम् इयं देवी दुर्गा एव अमारयत्। देवी भागवतोपपुराणानुसारं शुंभ निशुंभौ अहंकार विषय सुखयोः प्रतीकौ स्तः। देवी भागवतोपपुराणानुसारं धूम्रलोचनाः आलस्यस्य प्रतीको भवति। देवी भागवतोपपुराणानुसारं चंडमुंडौ रागद्वेषयोः प्रतीकौ स्तः। देवी भागवतोपपुराणानुसारेण रक्तबीजः वासनायाः प्रतीको भवति। आनंदमयतायाः अभिव्यक्तिः शुंभ निशुंभयोः प्रसंगे उक्ता अस्ति। देवी भागवतोपपुराणे देवी भागवतोपपुराण दृष्ट्या इदं जगत् शक्ति शक्तिमद्भ्यां व्याप्तम् अस्ति। देवी भागवतोपपुराण दृष्ट्या पंचमं पुराणं श्रीमद्भागवत महापुराणं भवति। यस्मिन् पुराणे श्रीहरिचरितम् इत्युक्ते विष्णोः चरितं वर्णितम् अस्ति। तच्च पुराणम् उत्तमपुराणं भवति इति देवी भागवत उपपुराणम् आमनति, स्वीकरोति, कथयति। देवी भागवतोपपुराणे देव्याः दुर्गायाः माहात्म्यं वर्णितम् अस्ति। श्रीमद्भागवतस्य मंगलपद्यं भवति यथा जन्माद्यस्य यतः इति। श्रीमद्भागवतस्य मंगलपद्यं गायत्र्यार्थं प्रकाशयति। देवी भागवतोपपुराणस्य मंगलपद्यं यथा यत्राधिकृत गायत्री गायत्र्या च समारंभः गायत्री भाष्य रूपोऽसौ इति। गायत्री प्रतिपाद्य देवाः विष्णुः भवति यथा ध्येयं सदा सवितृ मध्यवर्ती इति। अत्र सूर्यस्तवानुसारं विष्णुः देव भवति, न तु देवीस्तवानुसारम्। हयग्रीव ब्रह्मविद्या प्रसंगाः श्रीमद्भागवत महापुराणे षष्ठ स्कंधे अष्टमाध्याये आलोचिताः। देवी भागवतोपपुराण दृष्ट्या ब्रह्मविद्यायाः उपदेशं दधीचि मुनिः एव अददात्। स्वर्गवैद्यौ अश्विनी कुमारौ द्वौ एव आस्ताम्। दधीचः शिरः अश्विनी कुमारौ
एव छेदयामासतुः दधीची हयग्रीव शिरसा ब्रह्म विद्यायाः उपदेशम् आप्नोत्। नारायण कवचस्य अन्य नाम हयग्रीव ब्रह्म विद्या भवति। दधीचेः अस्थिना वज्रस्य निर्माणम् अभवत्। बल्लालसेनः दानसागर ग्रंथे भागवत पदेन श्रीमद् भागवत महापुराणम् अंगीकरोति, न तु देवी भागवतोपपुराणम् अंगीकरोति। देवी भागवतोपपुराणानुसारं सत्वगुणात् जागरणं जायते। देवी भागवतोपपुराणानुसारं रजोगुणात् स्वप्नाः जायते। देवी भागवतोपपुराणानुसारं तमोगुणात् सुसुप्तिः जायते। देवी भागवतोपपुराण दृष्ट्या जीवस्य तिस्राः अवस्थाः भवन्ति। ताश्च अवस्थाः इत्थं भवन्ति यथा नंबर 1 जाग्रदवस्था, नंबर 2 स्वप्नावस्था, नंबर 3 सुषुप्त्यवस्था इति। देवी भागवतोपपुराण दृष्ट्या तुरीयावस्था इत्युक्ते चतुर्थावस्था निर्गुणावस्था भवति। देवी भागवतोपपुराणानुसारं परमात्मनः स्वाभाविकी अवस्था इयं तुरीयावस्था इत्युक्ते चतुर्थावस्था भवति। मद्वयं भद्वयं चैव व्रत्रयं वः चतुष्टयं अनापलिंगकुस्कानि पुराणानि प्रचक्ष्यते। अयमेव श्लोकः देवी भागवतोपपुराणे एव वर्तते। अद्य देवी भागवतोपपुराणस्य विषये वयम् आलोचनां कृतवन्तः। एतावत् पुराण सीरीज पुराण क्रमः आसीत्। इतः परम् अन्यः क्रमः आगमिष्यति। अतः सर्वे भवन्तः श्रद्धया शृण्वन्तु। तस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।